भुवनार्विश्वा परो दिवापरहेनावृतिमेधावति महिनागम्बभूव ॐ शान्ति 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 अक्षवेः विश्वाश्रियो ओर्वप्रामर्त्यादिगतो देव्यो भूवताः ज्योतिषापाधते तमाः निरस्वतामस्मृतोजं देव्याः यदि अपेदुहातते तमाः शानो अद्यस्यामन्निधेयामन्नविक्ष्महि वृक्षेण वादिदिम्बयाः विग्रामासो विक्षरति पद्मन्तो निपक्षिणाः विश्येनातश्च दर्तिनाः यावयाः वृक्याः मृगतैवयसे नमोर्मे अथानस्वराधिता शारुणेवयातया मन्यो वेदद्वज्रदाय गदामोजः पुष्यति विश्वमावृषः आर्यानुमासमार्यन्तया आयुधा सहस्रतेन सहस्रदा मन्यदेवाचदेवो मन्यर्होतावरणो जातवेदाः मन्यं विषयते मानुषीर्या पाणिनो मन्योतमसासुरोषाः ब्रह्मी मन्योतमसस्तवीर्यान्तमसाजामिदहि शत्रोः